पावकः निहितोऽग्निः समिद्धः पावकः समिद्धो अग्निः पावकः प्रतिवाहः समिद्ध इति साम्यद्धः सुमेधाः निहितः इति प्रतिवाहः निहितः पृथिव्या मेधा प्रतिवः पावको होताः निहितोऽग्निः समिद्धः पावकः समिद्धो अग्निः पावकः प्रतिवाहः समिद्ध इति साम्यद्धः सुमेधाः निहितः मेधा देवः निहितः पृथिव्या मेधा इति सोमेधाः इति निहितः देवस्सु मेधा प्रतिवः पावको होताः पृथिव्यां प्रत्यङ् होताः पावकः निहितोऽग्निः समिद्धः पावकः प्रतिवाहः समिद्धो अग्निः प्रतिवस्सु मेधाः समिद्ध इति साम्यद्धः मेधा देवः निहितः देवो देवान् निहितः पृथिव्या देवान् देवस्सु मेधा प्रतिवः पावको होताः इति निहितः होताः पावकः पृथिव्यां प्रत्यङ् पावकः प्रतिवाहः विश्वानि प्रतिवस्सु मेधाः विश्वानि भुवनानि मेधा देवः भुवनानि विश्वानि प्रत्यङ् पृथिव्यान् निहितोऽग्निः समिद्धः देवो देवान् समिद्धो अग्निः देवान् यजतु समिद्ध इति साम्यद्धः देवान् देवस्सु मेधा प्रतिवः पावको होताः निहितः होताः पावकः निहितः पृथिव्या पावकः प्रतिवाहः निहित इति निहितः देवस्सु मेधाः पृथिव्यां प्रत्यङ् मेधा देवः प्रत्यङ् विश्वानि देवो देवान् विश्वानि भुवनानि देवान् यजतु भुवनान्यस्थात् अग्निः भुवनानि विश्वानि प्रत्यङ् पृथिव्या निहितोऽग्निः समिद्धः यजतु देवान् देवस्सु मेधाः प्रतिवः पावको होताः समिद्धो अग्निः होताः पावकः समिद्ध इति साम्यद्धः पावकः प्रतिवाहः निहितः देवस्सु मेधाः निहितः पृथिव्या सुमेधा देवः निहित इति निहितः देवो देवान् पृथिव्यां प्रत्यङ् देवान् यजतु प्रत्यङ् विश्वानि अग्निः विश्वा